शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरो तोयनिधिवगाह्य स्थितः पृथिव्या इव मानदण्डः। आमेखलं संचरतां घनानां छायामधः सानुगतां निषेव्य। आमेखलं संचरतां घनानां छायामधः सानुगतां निषेव्य। आमेखलं संचरतां घनानां छायामधः सानुगतां निषेव्य। उद्वेजता वृष्टिभिराश्रयन्ते शृङ्गाणि यस्यातपवन्ति सिद्धाः। उद्वेजिता वृष्टिभिराश्रयन्ते शृङ्गानि यस्यातपवन्ति सिद्धाः। उद्वेजिता वृष्टिभिराश्रयन्ते शृङ्गानि यस्यातपवन्ति सिद्धाः। आमेखलं संचरतां घनानां छायाम् अधः सानुगतां निषेव्य। उद्वेजिता वृष्टिभिः आश्रयन्ते शृङ्गाणि यस्य आतपवन्ति सिद्धाः। यस्य आतपवन्ति सिद्धाः किम् आश्रयन्ते आश्रयन्ते उद्वेजिताः आश्रयन्ते के उद्वेजिताः इति विशेषणं भवति। सिद्धाः आश्रयन्ते कानि आश्रयन्ते शृङ्गाणि आश्रयन्ते किं कृत्वा कीदृशानि शृङ्गाणि आतपवन्ति शृङ्गाणि आश्रयन्ते। कस्य यस्य कथं भूताः सन्तः आश्रयन्ते उद्वेजिताः आश्रयन्ते। उद्वेजिताः काभिः उद्वेजिताः वृष्टिभिः उद्वेजिताः किं कृत्वा निषेव्य कां निषेव्य छायां निषेव्य कथं भूतां सानुगतां निषेव्य कुत्र अधः सानुगतां अधः केषां घनानां कथं भूतानां संचरताम् आमेखलं संचरताम् इति। तर्हि सिद्धाः आमेखलं संचरतां घनानाम् अधः सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सन्तः यस्य आतपवन्ति शृङ्गाणि आश्रयन्ते। सिद्धाः आमेखलं संचरतां घनानां घनानाम् अधः सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सन्तः यस्य आतपवन्ति शृङ्गाणि आश्रयन्ते। सिद्धाः हिमालयेषु तपः कुर्वन्तः भवन्ति। मेखला नाम साधारणतया किं भवति कटिभागस्य मेखला इति संज्ञा। तद्वत् पर्वतस्यापि मेखला भागः इति चिन्तयितुं शक्यते। नाम मध्यप्रदेशः नाम बहु उन्नतं भवति चेत् तस्य मध्यप्रदेशः मेखला इति वक्तुं शक्यते। तर्हि एते सिद्धाः ये भवन्ति ते साधारणतया मेघानां छायाम् आश्रित्य तपः कुर्वन्तः भवन्ति। मेघाः अपि कथं सन्ति सानुगतां किं घनानाम् आमेखलं संचरताम् एवं भवति खलु। तेषां किञ्चित् हैट् भवति तावत्पर्यन्तमेव ते भवन्ति। तस्य उपरि अपि पर्वतः स्यान्नाम बहुधा दृश्यते खलु। तर्हि ते मध्यभागं यावत् हिमालयस्य मध्यभागं यावत् ते सन्ति। तर्हि आमेखलं संचरतां घनानां तर्हि तावत् मध्यप्रदेशपर्यन्तं ये सञ्चरन्ति मेघाः तेषां छायां सानुगता सानुः नाम किं पर्वतस्य श्रेणिः या भवति तस्य सानुः इति संज्ञा।
क्लिफ् इति वक्तुं शक्यते। तर्हि तत्र सानुगतां तत्र छायां घनानां नाम मेघानां या सानुगता छाया तादृशछायाम् आश्रित्य नाम उपरि सन्ति ते तस्य अधः छाया अस्ति सानुभागे तत्र सिद्धाः उपविश्य ते तपः आचरन्तः भवन्ति। किन्तु एते यदा वृष्टिभिः उद्वेजिताः भवन्ति तत्र यावत् स्थित्वा तत्र तं संसेव्य नाम तत्र स्थित्वा तपः कुर्वन्तः यदा वृष्टिभिः उद्वेजिताः भवन्ति यदा वृष्टिर्भवति तर्हि मेघस्य अधोभागे वृष्टिर्भवति उद्वेजिताः नामने ते अत्यन्तं क्लेशम् अनुभवन्तः यतः त्रस्ताः सन्तः किं भवन्ति ते शिखरपर्यन्तं गच्छन्ति उद्वेजिताः सन्तः यस्य आतपवन्ति शृङ्गाणि आश्रयन्ते तत्र तु आतपः अस्ति शिखरभागे किमर्थं तावदुपरि मेघाः न गच्छन्ति नाम अनेन किमुच्यते तस्य उन्नतिः कथं हिमवत्पर्वतानाम् औन्नत्यं यदा वृष्टिर्भवति एते वृष्टिः कुतः भवति मेघात् भवति तर्हि मेघस्य उपरि गच्छामश्चेत् वृष्टिर्नास्ति अतः एते यदा वृष्टिर्भवति तदा उपरि गत्वा यस्य आतपवन्ति शृङ्गाणि आश्रयन्ते शृङ्गप्रदेशं गत्वा ते तपः कुर्वन्ति इदं दृश्यते खलु किं प्लेन् मध्ये अपि गच्छामः किं मया इदानीमेव यदा दिल्ली गतम् अत्यन्तं शैत्यमासीत् अधः वृष्टिवदासीत् सर्वं किं ग्लूमी किन्तु उपरि गच्छामश्चेत् उपरि सर्वम् आतपः कोट् सर्वं धृतं तदा तु स्वेदः एव भवति किं प्लेन् मध्ये अपि स्वेदः एव भवति यदा पुनः लैंडिंग कृते पुनः अधः आगतं तदारभ्य पुनः इदम् अत्यन्तं भिन्नं भाति नाम मेघानाम् उपरि तु अन्यादृशी एव स्थितिः मेघस्य अधः एव सर्वम् अपि नाटकं प्रचलति तर्हि तत् अनेन किं भवति एकं तु तत्र सिद्धाः संस्थित्य नाम ते तत्र तपः आचरन्ति इति ज्ञायते एतेषाम् औन्नत्यमपि कियदित्यपि ज्ञायते आमेखलम् इदं नपुंसकलिङ्गमेव अकारान्त नपुंसकलिङ्गशब्दस्य नपुंसकलिङ्ग आमेखलशब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं संचरतां तकारान्त पुंलिङ्ग इदं क्रियाविशेषणं भवति संचरताम् इत्यस्य अतः द्वितीया वक्तव्यम् आमेखल संचरतां तकारान्त पुंलिङ्ग संचरत् शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं घनानाम् अकारान्त पुंलिङ्ग घनशब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं छायाम् आकारान्त स्त्रीलिङ्ग छाया शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं अधः इत्यव्ययम् अधः अव्ययम् सानुगताम् आकारान्त स्त्रीलिङ्ग सानुगता शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं निषेव्य अव्ययम् उद्वेजिताः आकारान्त अकारान्त पुंलिङ्ग उद्वेजित शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं वृष्टिभिः इकारान्त स्त्रीलिङ्ग वृष्टि शब्दस्य तृतीया विभक्ति बहुवचनान्तं रूपं आश्रयन्ते आङ् इत्युपसर्गपूर्वक श्री सेवायाम् आङ् इति उपसर्गपूर्वक श्री सेवायाम् इति धातोः किं लटि प्रथमपुरुष आत्मनेपदे आत्मनेपदे लटि प्रथमपुरुष बहुवचनान्तं रूपं शृङ्गाणि अकारान्त पुंलिङ्ग नपुंसकलिङ्ग शृङ्गशब्दस्य प्रथमा विभक्ति शृङ्गाणि आश्रयन्ते द्वितीया विभक्ति द्वितीया विभक्तौ बहुवचनान्तं रूपं यस्य दकारान्त पुंलिङ्ग यच्छब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं आतपवन्ति आतपवत् शब्दस्य तकारान्त नपुंसकलिङ्ग आतपवत् शब्दस्य द्वितीया विभक्ति बहुवचनान्तं रूपं सिद्धाः अकारान्त पुंलिङ्ग
सिद्धशब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपम् आमेखलं मेखलम् अभिव्याप्य आमेखलं अथवा अव्ययीभा- आमेखलात् इति आमेखलाद् आमेखलम् इत्यपि अव्ययीभावः यत्किञ्चित् वा भवतु सानुगतां सानूनि सानूनि गता सानुगता द्वितीया सानूनि गता सानुगता आतपवन्ति आतपः अस्य अस्ति इति आतपवत् तानि आतपवन्ति आमेखलं संचरतां घनानां छायामधः सानुगतां निषेव्य उद्वेजिता वृष्टिभिराश्रयन्ते शृङ्गाणि यस्यातपवन्ति सिद्धाः पदं तुषारश्रुतिधौतरक्तं यस्मिन्न दृष्ट्वापि हतद्विपानाम् पदं तुषारश्रुतिधौतरक्तं यस्मिन् अदृष्ट्वापि हतद्विपानां पदं तुषारश्रुतिधौतरक्तं यस्मिन् अदृष्ट्वापि हतद्विपानां विदन्ति मार्गं नखरन्ध्रमुक्तैर्मुक्ताफलैः केसरिणां किराताः विदन्ति मार्गं नखरन्ध्रमुक्तैर्मुक्ताफलैः केसरिणां किराताः विदन्ति मार्गं नखरन्ध्रमुक्तैर्मुक्ताफलैः केसरिणां किराताः पदं तुषारश्रुतिधौतरक्तं यस्मिन् अदृष्ट्वा अपि हतद्विपानां विदन्ति मार्गं नखरन्ध्रमुक्तैः मुक्ताफलैः केसरिणां किराताः विदन्ति किराताः विदन्ति किं विदन्ति किराताः मार्गं विदन्ति किराताः मार्गं विदन्ति कैः मुक्ताफलैः कथं भूतैः नखरन्ध्रमुक्तैः मुक्ताफलैः केसरीणां मार्गं केषां मार्गं विदन्ति केसरीणां मार्गं विदन्ति कथं भूतानां हतद्वीपानां केसरीणां मार्गं विदन्ति किं कृत्वा किं कृत्वा किं न कृत्वा वा किं कृत्वा अदृष्ट्वा अपि अदृष्ट्वा अपि किमदृष्ट्वा पदम् अदृष्ट्वा कथं भूतम् तुषारश्रुतिधौतरक्तं पदम् तर्हि यस्मिन् किराताः तुषारश्रुतिधौतरक्तं यस्मिन् किराताः हतद्विपानां केसरिणां तुषारश्रुतिधौतरक्तं पदम् अदृष्ट्वा अपि नखरन्ध्रमुक्तैः मुक्ताफलैः मार्गं विदन्ति यस्मिन् किराताः हतद्वीपानां केसरीणां तुषारश्रुतिधौतरक्तं पदम् अदृष्ट्वा अपि नखरन्ध्रमुक्तैः मुक्ताफलैः मार्गं विदन्ति यस्मिन् नाम यस्मिन् हिमवत् पर्वते अथवा हिमालयेषु यस्मिन् हिमवति किराताः नाम तत्र जातिविशेषः किराताः नाम ते प्रायः अरण्यप्रदेशेषु जीवमानाः तत्र जातिविशेषस्य किरातः इति संज्ञा आदिवासी ट्रैब् सः शब्दः अस्माभिर्न प्रयोक्तव्यः दट् इस् अ वेस्टर्न् इण्डोलाजिकल् वर्ड् आदिवासी इति अथवा अस्माभिः वनवासी इति वक्तुं शक्यते वनवासी ट्रेडिशन्स् इति वक्तुं शक्यते वस्तुगत्या तेषां तथैव इदमस्ति यत् तेषां स्थितिरेव किम् अरण्येषु भवति अनन्तरं ते किं they were even considered to be one of the first defenders of the kingdom also. नाम तेषां
केषां किङ्गडम्? जीवनमेव नाम यस्य यत्र कुत्र एकः राजा भवति चेत् तस्य राजधानी नगरं भवति। नगरस्य परितः अरण्यं भवेदेव। तस्मिन् अरण्ये किराताः एव भवन्ति। So they are the first line of defense of any kingdom. इदमपि तत्र अर्थशास्त्रे लभ्यते। तत् किं केचन वदन्ति यत् किम् अत्र वनवासी जनानां किमपि तत्र योगदानमेव नास्ति इतिवत् ते सर्वेपि तिरस्कृताः, कुत्रापि तेषां विषये नैव उपलभ्यते, वैदिकसाहित्ये कुत्रापि नोपलभ्यते, अन्यत्रापि कुत्रापि तेषां जीवनं कथं भवेत् इत्यादि विषयेषु तथा किमपि नास्ति इति ते वदन्ति। एकं तु अस्ति निषादस्थपतिं याजयेत् इत्यत्र तु निषादस्थपतिः इति तत्र मीमांसायां तु श्रूयते एव। निषादस्थपतिशब्देन तत्र वस्तुगत्या किरातानां राजा एव निषादस्थपतिर्भवेत्। तावदेव न एतादृशं सर्वम् अर्थशास्त्रं सर्वत्रापि तत्र तेषां स्थितिः तेषां जीवनं कथं स्यात् इत्यादि विषयेष्वपि उपलभ्यते। तर्हि भवतु तत्सर्वं। तर्हि एते किराताः यदा तेषां नाम सिंहः अनेन किं ज्ञायते इत्युक्तौ हिमालयेष्वपि सिंहः आसीत् इति, सिंहसञ्चारणम् आसीत् इति सञ्चारः। तर्हि कथं ज्ञायते सिंहः अस्ति इति चेत् वस्तुगत्या कथं भवेत्, तत् किमपि किं मारयति, तेन तद् रक्तं प्रसरति, यतः हस्तैरेव खलु, तदनन्तरं तेनैव खलु गच्छति। तर्हि साधारणतया अन्यत्र क्वचित् भवति चेत् हस्ते तत्र यद् गलितं रुधिरं तद्वशात् ज्ञायते अत्र, अनन्तरं पग्मार्क्स् इत्यादिकम् उच्यते, तद्वशात् ज्ञायते अत्र सिंहः आसीत्, अस्मिन् मार्गे सिंहः अस्ति इत्यादिकं ज्ञायते। किन्तु अत्र कथमस्ति इत्युक्तौ हतद्विपानां केसरिणां पदं, हतद्विपानां नाम किम्, एते सिंहाः किं गजानां इदं ज्ञायते खलु, यत् गजान् हन्तुं केवलं सिंहः एव पारयति, अन्यः न कोऽपि किं मृगविशेषः गजं हन्तुं न शक्नोति। केवलं तादृशसामर्थ्यं सिंहस्य एकस्यैव अस्ति गजस्य हननार्थं। तदपि तथा सुलभं नास्ति, तस्यापि क्लिष्टकरमेव, तथापि एकस्य सिंहस्यैव तादृशी शक्तिरस्ति यत् गजमपि मारयेत् सः इति। तर्हि हतद्विपानां केसरिणां पदम् अदृष्ट्वापि, नाम तेषां पदं नाम किं, पग्मार्क् इति स्वीकर्तुं शक्यते। पदं नाम तदेव गमनमार्गं, पदचिह्नम् इति यदुच्यते, तददृष्ट्वापि हतद्विपानां नाम सिंहानां तेषां पदम् अदृष्ट्वापि ते जानन्ति स्म। किमर्थं न अदृष्ट्वा, तुषारधौतरक्तं पदं तत्, तुषारश्रुतिधौतरक्तं। तुषारः नाम किं, हिमं, हिमस्य श्रुतिः नाम श्रवणं, नाम स्रोतः। हिमं यदस्ति तत् स्रवति अपि। तर्हि तेन इदं रक्तं धौतं, रक्तं नाम किं, रुधिरं धौतं, नाम तत् गलितं, तद् गतम्, अतः तत्र नैव रक्तं दृश्यते। तादृशं यत् पदम् अस्ति तद् अदृष्ट्वा अपि ते जानन्ति अस्मिन् मार्गे सिंहः आसीत् इति। कथं जानन्ति इत्युक्तौ नखरन्ध्रमुक्तैः मुक्ताफलैः मार्गं विदन्ति। गजस्यापि मुक्ताफलं भवति इति। मुक्तं नाम ज्ञायते, पर्ल्, मोती। किं नखरन्ध्रमुक्तैः, तेषां नाम सिंहस्य नखरन्ध्रेभ्यः मुक्तानि यानि मुक्ताफलानि, तैः केसरिणां मार्गं ते विदन्ति इति। तर्हि साधारणतया शङ्का भवेत्, कथं भवति, किं गजस्य मुक्ताफलं किम् इति भवति। तर्हि तत्र गरुडपुराणे द्विपेन्द्रजीमूतवराहशङ्ख मत्स्याहि शक्त्युद्भव वेणुजानि मुक्ताफलानि प्रथितानि लोके तेषान्तु शुक्त्युद्भवमेव भूरि इति। तर्हि गजात्, मेघात्, जीमूतः नाम वेगः, वराहात्, शङ्खात्, मत्स्यात्, सर्पात्, शुक्तितः, एवमेव वेणुभ्यः अपि, वेणुः नाम बेम्बू, ततः अपि मुक्तानि। वेणुतः तु ज्ञायते, दृष्टं वा कदाचित्, तस्य यत् रूट् वत् भवति
तत्र मुक्तं नाम सर्वदा पर्ल् इव एव भवेत् इति न, तत्र मुक्तवदेव भवति एकं रौण्ड् एकं, तदपि मुक्तमिति अभिप्रायः। अनन्तरं वराहस्य तु ज्ञायते, तस्य यदा तदन्तः मुक्तवत् भवति तद् शङ्खेभ्यः अपि मुक्तवत् किञ्चित् निस्सरति कदाचित्। मुक्तं नाम किम्, इट्स् एसेन्शियलि सम् कैण्ड् आफ् कैल्शियम् कैण्ड् आफ् फार्मेशन्, तादृशं किञ्चित् भवति। किन्तु इदं मत्स्यादपि मुक्तम् आगच्छति, कैविलियर् वा किमपि उच्यते, द कास्ट्लियेस्ट् फिश् फुड् किमपि अस्ति, तदपि मुक्तवदेव भवति, द्रष्टुं मुक्तवदेव भवति। That comes from that is essentially egg or something, that kind of, which fish will have it inside it until it dies, until it delivers. Cavalier va किमपि उच्यते। किन्तु एतेषु शुक्त्युद्भवं मुक्तमेव अत्यन्तं श्रेष्ठम् इति दृश्यते। अत्र मुक्तं नाम किम् इत्युक्तौ, गजस्य मुक्तं नाम गजस्य दन्तस्य मूलभागः यः भवति तत्र भवति मुक्तम् इति। तदपि 6 वत्सरादूर्ध्वमेव तद् ज्ञायते मुक्तमस्ति इति। मुक्तवत् तत् फार्म् भवति, तदुत्तरं तद् किम् इदं भवति इति। सर्पेभ्यः मुक्तमिति वस्तुगत्या सर्परत्नमिति कदाचित् उच्यते। सर्पस्य शिरसि रत्नवद् एकम् इदं भवति, तत् कदाचित् मुक्तवद् भवति, कदाचित् वज्रवद् भवति। दट् इस् नथिङ्ग् बट् तत् यथा अस्माकं नखानि उद्भवन्ति खलु, तद्वत् सर्पस्यापि तथा भवति फार्मेशन्। तस्य कश्चन विशेषः, तदेव नागमणि इत्यादि शब्दैः प्रयुज्यमानः। सम् आर् इल्युमिनस्, सम् आर् नाट्, तादृशं। तर्हि अत्रापि यदा तत् गजं हन्ति सिंहः, तदा मुक्तं निस्सरति गजात्। तद् मुक्तं यत् निस्सृतं तद् हस्तात् पुनः निस्सृतं यदा भवति, तदा ज्ञायते ओ अत्र गजः मारितः सिंहेन। यतः गजस्य मारकः सिंहः एकः एव भवितुमर्हति, अतः तस्य मुक्तं दृष्टं चेत् ओ भवतु अत्र सिंहः आसीत् इति। एवं रीत्या किराताः सिंहस्य मार्गं विदन्ति यत्र हिमालये। तर्हि एकं तु अस्ति यत् हिमालयेषु तुषारः अस्ति, गजः अस्ति, गजस्य मारकः सिंहः अपि अस्ति इत्यादिकं तनेन। तर्हि यद्यदेतावता उक्तं तत्र अत्यन्तं समीचीनानि रत्नानि भवन्ति इति, औषधयः भवन्ति इति, तद्वदेव किराताः वसन्ति इत्यपि ज्ञायते। हिमस्तु अस्ति एव सर्वदा। इदानीं तत्र सो यु आर् लर्निङ्ग् अबौट् दि फ्लोरा एण्ड् फौना आफ् हिमालय, यु आर् लर्निङ्ग् अबौट् दि हैबिटेट् आफ् हिमालय। दीस् आर् आल् थिङ्ग्स् दट् यु मे हाव् टु। अनन्तरं सिद्धाः भवन्ति, तपः ते कुर्वन्ति इत्युक्तौ तत् जलचरप्रदेशात् बहु दूरे अस्ति इति ज्ञायते। औन्नत्यमुच्यते, यद् मेघेभ्यः अपि उपरि गच्छन्ति इत्यनेन। सो दीस् आर् आल्, सो दिस् इस् गिविङ्ग् यु अ होल् पिक्चर् आफ् वाट् हिमालयास् आर्। पदन्तुषा पदम् अकारान्त नपुंसकलिङ्ग पदशब्दस्य प्रथमा द्वितीया पदम् अदृष्ट्वापि द्वितीया विभक्ति एकवचनान्तं रूपं। तुषारश्रुतिधौतरक्तम् अकारान्त नपुंसकलिङ्ग तुषारश्रुतिधौतरक्तशब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं, यस्मिन् दकारान्त पुंलिङ्ग यच्छब्दस्य सप्तमा विभक्ति एकवचनान्तं रूपम्, अदृष्ट्वा त्वाप्रत्ययान्तम् अव्ययम्, अपि अव्ययं, हतद्वीपानां अकारान्त पुंलिङ्ग हतद्वीपशब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं, विदन्ति विदज्ञाने धातोः कर्तरि लटि प्रथमा पुरुष एक बहुवचनान्तं रूपं, मार्गम् अकारान्त पुंलिङ्ग मार्गशब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं, नखरन्ध्रमुक्तैः अकारान्त नपुंसकलिङ्ग मार्गः मार्गं जातं खलु, मार्गः जातः। अनन्तरं नखरन्ध्रमुक्तैः मुक्ताफलं, तद् नपुंसकलिङ्गं। नखरन्ध्रमुक्त अकारान्त नपुंसकलिङ्ग नखरन्ध्रमुक्तशब्दस्य तृतीया विभक्ति बहुवचनान्तं रूपं,
मुक्ताफलैः अकारान्त पुंलिंग मुक्ताफल शब्दस्य तृतीया विभक्ति बहुवचनान्तं रूपं केसरिणां नकारान्त पुंलिंग केसरिन् शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं किराताः अकारान्त पुंलिंग किरात शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं तुषारश्रुतिधौतरक्तं हतद्विपानां नखरन्ध्रमुक्तैः तुषारः तुषारस्य तुषारश्रुतिः तुषारश्रुत्या धौतं तुषारश्रुतिधौतं तुषारश्रुतिधौतं च तद्रक्तं रक्तं यस्य तत् रक्तविशिष्टं तत् पदं तुषारश्रुतिधौत रक्तं यस्य तत् तुषारश्रुतिधौतं रक्तं यस्य तत् तुषारश्रुतिधौतरक्तं हतद्वीपानां हताः द्वीपाः यैः ते हतद्वीपाः तेषां हतद्वीपानां नखरन्ध्रमुक्तैः नखस्य रन्ध्रः रन्ध्राणि नखरन्ध्राणि नखरन्ध्रेभ्यः मुक्ताः मुक्तानि नखरन्ध्रमुक्तानि तैः नखरन्ध्रमुक्तैः पदं तुषारश्रुतिधौतरक्तं यस्मिन् अदृष्ट्वापि हतद्वीपानां विदन्ति मार्गं नखरन्ध्रमुक्तैर्मुक्ताफलैः केसरिणां किराताः